श्रीगणेशाय नमः नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यं मायुक्मार्थसिद्धयेत् प्रथमं वक्त्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमम् नववम् बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसम्भं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धीकर लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रां मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रम् षड्भैर्मस्यै फलं लभे संवत्सरेण सिद्धिं च लभते नादृसंशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयत् तस्य विज्ञा भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणि सङ्कष्टनाशन श्रीगणेशस्तोत्रं सम्पूर्णम्